नमस्कारः। भारत सर्वकारस्य मानव संसाधन विकास मंत्रालयेन प्रायोजितायां ई पाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरा। अयभो मित्राणि, अद्य विषयः वर्तते ज्योतिषगणितम्। एवं च ज्योतिषगणितम् अधिकृत्य यत् खलु पत्रं निर्धारितं वर्तते तद् वर्तते द्वादशपत्रं सिद्धान्ततत्त्ववेकः, सिद्धान्ततत्त्ववेकस्य द्वितीयं खण्डम्। एवं च पाठः वर्तते दशमः पाठः सदोदयादिलक्षणम्। अयभो मित्राणि, कस्यापि पाठस्य काञ्चिद् उद्देश्यानि भवन्ति, तथैव अस्यापि पाठस्य मुख्योद्देश्यानां वर्णनम् अत्र मया संक्षेपेण क्रियते। दत्तावधानेन शृण्वन्तु। यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते राशीणां कुत्र कस्मिन् देशे च सदोदयादिलक्षणं भवतीति ज्ञातुम् उद्यतो भवति भविष्यति यः खलु पाठः पठिष्यति। तदनन्तरं राशीणाम् उदयासूनां साधनं कथं क्रियते इति अवगन्तुम् उद्यतो भविष्यति। गोले राशीणां सदोदयादिलक्षणस्य सैद्धान्तिकं वास्तविकं स्थितिञ्च प्रतिपादने दक्षो भविष्यति। अयभो मित्राणि, यथा भवन्तः जानन्ति, यथा राशीणाम् उदयासवः अस्य चर्चा प्रायशः सर्वेषु सिद्धान्तग्रन्थेषु कृतमस्ति। उत्तरदक्षिणगोलार्धे राशीणाम् उदयासूनां ज्ञानेन तेषां स्थानविशेषस्यापि ज्ञानं भवतीति ज्ञाने नैपुण्यम् आगमिष्यति। अक्षांश लम्बांशज्ञानेन राशीणां सदोदयादिलक्षणं केन प्रकारेण साध्यते इति ज्ञातुम् उद्यतो भविष्यति। अत्र पाठस्यास्य परिचयः मया समुपस्थाप्यते। ज्योतिषशास्त्रमिदं प्राचीनकालादेव कालविधानशास्त्ररूपेण प्रसिद्धं वरिवर्ति। तत्र ज्योतिषशास्त्रस्य सिद्धान्तस्कन्धे सिद्धान्तग्रन्थेषु कालगणनायाः विवेचनं प्राप्यते। कालोऽयं द्विविधं भवति, लोकानाम् अन्तकृतकालः, गणनात्मकः कलनात्मकः वा कालः। तत्र गणनात्मकः कालः ग्रहाणां गतिवशात् विभिन्नराशिषु स्थितिवशात् च उत्पद्यते। तत्र किं भवति, कालज्ञानं विज्ञाय ग्रहस्पष्टीकरणेनैव ग्रहस्पष्टीकरणेन सम्भवति। कालज्ञानं च दिनरात्रेः सापेक्षं भवति। अत एव ज्योतिषशास्त्रे कालज्ञानार्थं दिनरात्रिव्यवस्था कृता वर्तते। तत्र दिनं दिनेशस्य यतोत्र दर्शने तमोत्तमी हन्तुरदर्शने सति इत्याधारेण यावत्कालपर्यन्तं सूर्यस्य दर्शनं सम्भवति तावत्कालपर्यन्तं दिनम् इति उच्यते, यावच्च तस्य दर्शनं न भवतीति तावती रात्रिः। अतः सूर्योदयात् सूर्यास्तं यावत् दिनमानं, सूर्यास्तात् अग्रिमसूर्योदयं यावत् रात्रिमानं च भवतीति सिद्धं वर्तते। तत्र दैनन्दिने उदयास्ते क्षितिजाभिप्रायेण भवतः, अतः शङ्का इयम् आपतति यत् सूर्ये सम्पूर्णेऽपि भूगोले दिनरात्र्योः प्रवृत्तिः कथं भवति। भूगोलस्य स्वाङ्गभ्रमणेन सूर्यसम्मुखभागे दिनं, तद्विपरीतभागे च रात्रिः भवति। तत्र सूर्यः क्रान्तिवृत्ते भ्रमति, क्रान्तिवृत्ते च शरवे राशयः। क्रान्तिवृत्तस्य यत् प्रदेशः तिर्यक् स्थितो भवति तदल्पेन कालेन यच्चोर्ध्वस्थितो भवति तत् महता कालेन उदयं प्राप्नोति। अतः प्रत्येकराशेः उदयमानं समानं न भवति। तत्र मेषः स्वक्रान्त्या महत्तिरश्चीनो भवति, अतः मेषस्य अत्यल्प उदयमानं, वृषः तदल्पतिर्यक् स्थितो अतो अस्य उदयमानं मेषात् अधिकः। मिथुनस्य वृषभात् अत्यधिकम् उदयमानं भवतीति। तत्र नाडीवृत्तात् दक्षिणदिशि निजक्रान्तिवशा नताः मकरादयो राशयः याम्यक्षांशवशात् अनित्यत्वं प्राप्ताः भवन्ति, अतो अल्पकालेन उदयं प्राप्नुवन्ति। कर्कादिराशिवृत्तानि यदुत्तरदिशि नताः भवन्ति तत्र याम्यक्षांशवशात् ऋजुत्वम् आप्नुवन्ति, अतोधिकेन कालेन उदयं प्राप्नुवन्ति च। तत्र निरक्षदेशक्षितिज स्वदेशक्षितिजयोः अन्तरे
अहोरात्रवृत्ते चरखण्डकालः भवति। अतः निदक्षदेशस्य राशीणाम् उदयासुमाने चरसंस्कारः प्रदीयते, तदा ते स्वदेशीयराशीणाम् उदयासुमानं भवति इति। तत्र गोले एतादृशः प्रदेशोऽपि यत्र केचन दासयः सदोदिताः केचन च सदास्तत्त्वं गताः भवन्ति इति। एषा स्थितिः कदा भवति? एषा स्थितिः तत्र भवति यत्र परमक्रान्तिः अक्षांशात् अधिकं भवति इति। अक्षांशाः तत्र नवत्यंशैः क्रान्त्यंशविशोधनेन प्राप्ताक्षांशप्रदेशा एषा प्रदेशे एषा स्थितिः समापतति। अत्र ऊनसप्तति अंश विंशति कला अक्षांशप्रदेशेषु मासद्वयात्मिका दिनरात्रिमानं भवतः। एवं च किं भवति यत् अष्टसप्तति एवं च अष्टसप्तति अंशः पञ्चदशकला अक्षांशदेशेषु मासचतुष्टयात्मिका दिनरात्रिमानं भवतः। एवं च जुवस्थाने षड्मासात्मिका दिनरात्रिमानं भवति। तत्र रासेः उदयेन दिनम् अस्तेन च रात्रिमानं ज्ञायते। गोलराशीणां सदोदयादिलक्षणं विषये विस्तरेण विवेचनम् अत्र पाठेऽस्मिन् प्रस्तूयते। अयि भो मित्राणि, वस्तुतः किं भवति यत् क्रान्तिवृत्तं तु नाडीवृत्ताद् उत्तरे चतुर्विंशति अंशान्तरे गच्छति इति, नाडीवृत्तात् दक्षिणेऽपि तावन्मितम् एव गच्छति। किं भवति यत् यदा कोऽपि जनः ध्रुवस्थानात् कुत्र गच्छति, ध्रुवस्थानात् चतुर्विंशति अक्षांश न्यूने सति यदा गच्छति, तदा तत्र क्रान्तिवृत्तं क्षितिजानुकारं भवति इति। अतः यस्मात् स्थानात् सूर्यस्य उदयः दृश्यते तस्मिन्नेव स्थाने सूर्यस्तु अस्तत्वम् आप्नोति इति वैचित्र्यं वर्तते उदयास्तप्रसङ्गे। मित्राणि, अस्मिन् पाठे कानिचित् पारिभाषिकपदानि सन्ति, येषां ज्ञानं पाठस्यास्य सम्यक्तया अवबोधाय क्रियते। वस्तुतः यत् खलु प्रथमं पदं वर्तते तत्तु अतीवमहत्त्वपूर्णं वर्तते, तद् वर्तते क्रान्तिः। ध्रुवप्रोतवृत्तम् एवं नाडीवृत्तात् गृहं यावत् क्रान्तिः अपमः वा भवतीति। तत्र इयं क्रान्तिः कुत्र भवति? ध्रुवप्रोतवृत्ते। वस्तुतः नाडीवृत्तात् गृहं यावत् किं भवति? ग्रहस्तु सूर्यः क्रान्तिवृत्ते सञ्चरति, ग्रहाः स्वस्वविमण्डले भ्रमन्ति। सूर्यः यदा क्रान्तिवृत्ते भ्रमति तदा सूर्यस्य मध्यमाक्रान्ति एव स्फुटाक्रान्तिः भवति, तत्र कस्यापि संस्कारस्य आवश्यकता न दृश्यते। परञ्च अन्येषां ग्रहाणां कृते स्फुटाक्रान्तिः साधनीयाः भवन्ति च। अयभो मित्राणि, अपरं पदं वर्तते अक्षांशः। समस्थानध्रुवस्थानयोः अन्तरं खमध्या निरक्षखमध्ययोः अन्तरं च याम्योत्तरवृत्ते अक्षांशाः भवन्ति। तदनन्तरं वर्तते लम्बांशाः, खमध्य ध्रुवयोः अन्तरं लम्बांशाः भवन्ति। यथा किं भवति यत् नाडीवृत्तात् ध्रुवं यावत् नवत्यंशाः भवन्ति, अतः नवत्यंशाच्चेत् अक्षांशाः विशोध्यन्ते तदा लम्बांशो वशिष्यते। तदनन्तरं वर्तते क्षितिजवृत्तम्। किं भवति भूमिगर्भात् स्वदेशस्पृक्सूत्रं यत्र नभस्सदां गोले लग्नं खमध्यं स्यात् ख स्वस्तिकमपीरितम्। अर्थात् भूगर्भात् किं भवति, स्वदेशं स्पृष्ट्वा सूत्रं खमध्ये यत्र लगति तस्मिन् स्थाने किं भवति, खमध्यः भवति। तस्मात् खमध्यात् नवत्यंशैः विहितं वृत्तं किं भवति, क्षितिजवृत्तं भवति। अतः प्रत्येकस्थानस्थानां कृते क्षितिजवृत्तं तु भिन्नं भिन्नं भवति। निरक्षदेशे ये जनाः निवसन्ति तेषां कृतेपि उन्मण्डलवृत्तम् अर्थात् निरक्षदेशीयं क्षितिजम् उन्मण्डलवृत्तं भवति। एवं च निरक्षदेशात् अन्यत्र स्थानां कृते क्षितिजवृत्तं तु भिन्नं भिन्नं भवति। अनयोर्मध्ये यदन्तरं भवति तद् वर्तते चरखण्डकालः इति। तदनन्तरं वर्तते अहोरात्रवृत्तम्। ध्रुवस्थानात् द्विज्याचापांशैः विहितं वृत्तम् अहोरात्रवृत्तं भवति। एककेन्द्रगतत्वात् अहोरात्रवृत्तं नाडीवृत्तस्य समान्तरं भवति। ध्रुवस्थानादेव नाडीवृत्तस्य निर्माणः सञ्जायते।
तदनन्तरं धुरस्थानात् एव द्विज्याचापांसैः अहोरात्रवृत्तं भवति। अतः अनयोर्मध्ये किं भवति, यत् अंशतुल्यात्मकम् अन्तरं समायाति, क्रान्तितुल्यात्मकम् अन्तरं भविष्यति च। तदनन्तरं दत्तावधानेन शृण्वन्तु, किं वर्तते पाठस्यास्य वृत्तचित्रम्। अर्थात् प्रथमं वर्तते गोलः, गोलस्य भेदद्वयं क्रियते, खगोलः भगोलश्च। खगोले के विषयाः भवन्ति, कानि कानि वृत्तानि भवन्ति, यथा नाडीवृत्तं, क्रान्तिवृत्तम्, अहोरात्रवृत्तं, क्षितिजवृत्तम् इत्यादयः। अत्र क्रान्तिवृत्ते किं भवति, द्वादश राशयः भवन्ति। अहोरात्रवृत्ते किं भवति, यत् अहोरात्रवृत्ते तु प्रतिदिनं सूर्यं दिनरात्र्योः मानस्योत्पत्तिः करोति। तदनन्तरं दिनरात्रिमानं केन प्रकारेण समागच्छति, मासद्वयात्मकम्, अहोरात्रात्मकं, मासचतुष्टयात्मकं, षड्मासात्मकं दिनप्रमाणम्, एतेषां स्थितिः कदा भवति, कुत्र कुत्र भविष्यति च इत्यादिकानां चर्चा अस्मिन् पाठे वयं करिष्यामः। प्रथमं तावत् पाठस्यास्य आरम्भात् पूर्वं मूलश्लोकस्य चर्चा क्रियते। राशीणां सदोदयास्तयोः लक्षणविषये सिद्धान्ततत्त्वे के आचार्य कमलाकरेण त्रिप्रश्नाधिकारे प्रतिपादयति, लम्बांसका यत्र परापमांसा समा च तत्र पवमण्डलायं, कुजं च मे स्वोद्गमनस्य काले न्यथा च तत्कीटमुखं च तत्र, सदा कुजोर्ध्वं प्रवह भ्रमेण भ्रमत्यधो नख्रमुखं च तद्वत्, लम्बाधिकाक्रान्तिरुदच्चयस्य तावच्च तावच्छितिजोर्ध्वगः सा, एवं विलम्बाभ्यधिका नृकस्था क्रान्तिश्च तावत् सकुजादधस्थः। अनेनैव प्रकारेण पुनः अग्रे कथयति, कुच्छन्न चापोन पलांसतोल्पा यस्य स्फुटाद्यापमहीनखाङ्का तद्भं सदैवोदितमुह्यमाद्यैर्निर्दिष्टचिह्ने स्वकुपृष्ठा संस्थे। कु इत्युक्ते भूमौ। अत्र श्लोकस्य व्याख्या मया अत्र संक्षेपेण क्रियते। लम्बांसका अर्थात् खमध्य द्वयोः अन्तरम्। अत्र लम्बांसः इति यस्मिन् देशे परमापमांसाश्च इत्युक्ते परमाक्रान्तितुल्याः भवन्ति, तत्र अर्थात् अस्मिन् देशे अपमण्डलाभम् अर्थात् क्रान्तिवृत्तं, कुजम् इत्युक्ते क्षितिजवृत्तं, मेषोद्गमनस्य अर्थात् मेषराशेः उद्गमनस्य काले अर्थात् समये, अन्यथा इत्युक्ते भिन्नप्रकारेण, न इत्युक्ते नैव। अनेन प्रकारेण एतानि पदानि अत्र वर्णितानि सन्ति। पुनः चेद् अत्र अस्य सरलार्थः क्रियते, तदा किं स्वरूपं समागच्छति, शृण्वन्तु। अत्राशयोऽयं विद्यते यत् देशे विदेशे च स्थानविशेषे कुत्र कुत्र राशयः सदोदिताः भवन्ति, तत्र कथितम् आचार्येण देशविशेषस्य लम्बांसाः परमक्रान्त्यंशतुल्या भवन्ति, तत्र क्रान्तिवृत्तक्षितिजवृत्तयोः सम्पातः मेषराशे हृदयकाले अन्यथा नैव भवति, तत्र कर्कराशेः आरम्भकालः सदा क्षितिजात् ऊर्ध्वभागे भवति, एवं च क्षितिजात् अधोभागे मकरराशेः आरम्भस्थानं भवति। एतयोः द्वयोः राशयोः भ्रमणं प्रवहवायुवशात् आचार्यैः स्वीकृतम्। अर्थात् यत्र लम्बांसाः चतुर्विंशति अंशमितं भवति, तत्र अक्षांसाः नवत्यंशाच्चेत् चतुर्विंशति अंशाः विशोध्यन्ते, तदा षड्षष्ठि अंशाः भवन्ति, यतोहि परमक्रान्त्यंशः अपि चतुर्विंशति अंशात्मकं भवति। क्रान्तिलम्बांसयोः समत्वात् मेषान्तो उदयकालः अन्यथा नैव सम्भवति, एवञ्च उत्तरगोले यदा सूर्यः भ्रमति तदा तस्मिन् गोले यदा उत्तरक्रान्तिलम्बांसाः अधिको भवति, तावत् पर्यन्तं सूर्यादिचलनक्षत्रं क्षितिजस्य ऊर्ध्वभागे भवति। तेनैव प्रकारेण लम्बांसाः दक्षिणाक्रान्तिः यावत् पर्यन्तं भवति, तावत् तत् सूर्यादिचलनक्षत्रं क्षितिजस्य अधोभागे स्थितो भवति। अर्थात् क्रान्तिः यदा लम्बांसाः अधिकाः भवति, तदा द्विज्याचापांसाः अक्षांसात् अल्पाः भवन्ति। उत्तरगोले कीदृशी स्थितिः भवति, उत्तरगोले अक्षांसाः द्विज्याचापम् अल्पं कारणात् अहोरात्रवृत्तं क्षितिजात् उपरि आगच्छति। अनेनैव प्रकारेण अक्षांसैः क्षितिजदिक्चापं न्यूनकरशेषेन यस्य राशेः उत्तरस्पष्टद्विज्याचापांसाः आगच्छन्ति, तत् स्वभूपृष्ठात् मनुष्याणां दृष्टिचिह्नात् सर्वदा उदितं तिष्ठतीति। अत्र उपपत्तिः क्षेत्रमाध्यमेन, अनेन प्रकारेण राशीनाम् उदयास्तं
सदोदयास्त लक्षण च द्रष्टुम शक्यते पश्यन्तु तावत् चित्रमिदम्। अस्मिन् चित्रे किं वर्तते यत् कर्करेखा वर्तते, उत्तरीय गोलः वर्तते, तदनन्तरं ना इत्युक्ते मध्यरेखा वर्तते, उत्तरगोलः वर्तते, दक्षिणगोलः वर्तते। तदनन्तरं किं भवति यत् अत्र ज झ चिह्नं वर्तते, उत्तर दक्षिण ध्रुवौ वर्तते। अस्मिन् क्षेत्रे उध्रु इत्युक्ते उत्तरी ध्रुवः, दध्रु इत्युक्ते दक्षिणी ध्रुवः, तदनन्तरं नाना इत्युक्ते नाडीवृत्तं वर्तते, मध्यरेखा यस्य संज्ञा कृता वर्तते। अत्र अक्षांशानाम् अभावः भवति, यतोहि अत्र क्रान्तिः शून्या भवति। इतः उपरि उत्तरध्रुवे उत्तरगोलः, दक्षिणध्रुवसमक्षे दक्षिणगोलः भवति इति नाडीवृत्तात् एव ऊर्ध्वाधः क्रमेण अक्षांशानाम् उपपत्तिः भवति ध्रुवपर्यन्तं, यतोहि ध्रुवोन्नतिः नाम अक्षांशाः इति नियमेन। तत्र कर्कादौ सूर्यस्य परमक्रान्तिमानं 24 अंशात्मिका मन्यन्ते। सम्प्रति अयनांशचलनत्वात् क्रान्तिः अपचीयते, अतः अद्यत्वे परमक्रान्तिमानं 23 अंशः 26 कलात्मकं वर्तते। तत्र चेत् 90 अक्षांशाः विशोध्यन्ते, तदा लम्बांशाः भवन्ति। यत्र लम्बांशाः परमक्रान्तितुल्याः भवति तत्र राशीणाम् उदयमानं भिन्नं भिन्नं भवति। अनेन प्रकारेण उत्तरदक्षिणगोले राशीणाम् उदयास्तज्ञानम् अक्षांशानां लम्बांशानां ज्ञानानुरोधेन क्रियते। अत्र विषयसम्बद्धाः अन्ये श्लोकाः अपि ग्रन्थेऽस्मिन् प्राप्यते। तत्र श्लोकाः यथा प्रतिपादितं वर्तते, त्र्यंशयुग्नवरसाः पलांशकाः तत्र कार्मुकमृगौ न हि दृश्यौ, किं च कत्कर्किमिथुनौ किल दृष्टौ, सर्वदैवमथ नागनगाक्षः। साङ्घ्रयः किल सदैव न दृष्टं, तत्र वृश्चिकचतुष्टयं तथा दृश्यते च वृषभाच्चतुष्टयं, त्वेवमेव नवति प्रमितोक्षः। यत्र यत्र भदलं क्रियादिकं दृश्यते न हि तदा तुलादिकं, दक्षिण अक्षांशवशतः कथयन्ति व्यत्ययेन किल चोत्तरजाक्षे। पुनः अग्रिमे पङ्क्तौ किं कथयति, स्वस्वध्रुवेन्द्राधरसंस्थितयोश्च नाड्याः वयस्वक्षितिजाध ऊर्ध्वम् अदर्शनात् दर्शनतो मिथोऽस्ति व्यत्यासतो दिन रात्रिदिनप्रमाणम्। अत्र सिद्धान्तत्वविवेके श्लोकोऽयं प्रतिपादितं वर्तते। अत्र व्याख्यारूपेण पश्यन्तु, त्र्यंशयुग्नवरसाः अर्थात् राशेः अंशात्मकमानस्य तृतीयांशः अर्थात् 10 × 2 अनेन 20, 99 रसाः इत्युक्ते 6 अर्थात् 99 अत्र कथयति आचार्यः 79 अंशात्मकं मानम् एवं च 20 कलात्मकं फलभागः अक्षांशाः, यत्र इत्युक्ते यस्मिन् देशे तत्र तस्मिन् देशे कार्मुकमृगौ अर्थात् धनुर्मकरात् मकरराशौ नहि इत्युक्ते निश्चयेन नैव दृश्यौ अर्थात् दृश्यते, किञ्च कर्किमिथुनयोः अर्थात् कर्कमिथुनराशौ किल इत्युक्ते निश्चयेन दृष्टौ अर्थात् दृश्यौ भवतः सर्वदा अर्थात् सर्वस्मिन् काले। अनेन प्रकारेण एव नागनगाक्षः अर्थात् 78 अंशः 15 कला अक्षांशे साङ्घ्रयः तुल्यं तदा यदा भवेत् किल निश्चयेन सदैव सर्वस्मिन् काले नैव दृश्यम् अर्थात् दृश्यते। तत्र इत्युक्ते तस्मिन् स्थाने वृश्चिकचतुष्टयमर्थात् वृश्चिकादिश्चत्वारः राशयः वृश्चिकः धनुः मकरः कुम्भश्च दृश्याः नैव भवन्ति। तत्र नि अर्थात् च तस्मिन् देशे दृश्यते अर्थात् दृष्टाः भवन्ति। वृषभाच्चतुष्टयम् अर्थात् वृषादिचत्वारः राशयः अर्थात् वृषः मिथुनः कर्कः सिंहश्च सदैव दृश्याः भवन्ति। तत्र अनेनैव प्रकारेण 90 अर्थात् 90 अक्षांशप्रदेशे यत्र अर्थात् यस्मिन् देशे तत्र अर्थात् तस्मिन् देशे भदलम् अर्थात् क्रान्तिवृत्तस्य अर्धम् इत्युक्ते अर्धभागं, क्रियादिकम् इत्युक्ते कर्कादिकं, मेषादि षड्राशयः दृश्यते अर्थात् दृष्टाः भवन्ति, न हि निश्चयेन सदा सर्वदा तुलादिकं, तुलादिषड्राशयः उदिताः नैव भवन्ति। दक्षिणाक्षवशतः अर्थात् दक्षिणाक्षांशप्रदेशेषु कथयन्ति अर्थात् कथ्यन्ते व्यत्ययेन अर्थात् विपरीतेन किल अर्थात् निश्चयेन उत्तरी अक्षांशप्रदेशात् भिन्नं भवति। अनेन प्रकारेण नाड्याः वयक् स्वक्षितिजादधस्त अर्थात् नाडीवृत्तं स्वक्षितिजस्य अधोभागे अथवा
ऊर्ध्वम इत्युक्ते किं भवति अग्रे, ऊर्ध्वम अर्थात उपरि भागे, तदनन्तरम अदर्शनात् न दर्शनात्, दर्शनतो अर्थात यदा दर्शनम न भवति सूर्यस्य, मिथो अस्ति अर्थात परस्परं पश्यति, अनेनैव प्रकारेण व्यत्यासतो अर्थात विपरीत प्रकारेण दिनरात्रि प्रमाणं सदा समायाति। अत्र चित् सरलार्थस्य विषये विचार्यते, शृण्वन्तु। अत्र आशयोऽयं विद्यते यत् अक्षांशवशेनापि राशीणां दृश्यादृश्यत्वं विचार्यते, तत्र यस्य स्थानविशेषस्य अक्षांशाः ऊनसप्तति अंशः विंशति अंशकलातुल्या भवन्ति, तस्मिन् देशे धनुः मकर राशिश्च कदापि उदिताः नैव भवति, तथा तत्र च मिथुनकर्कराशिः सर्वदा उदिता भवन्ति। अनेनैव प्रकारेण किं भवति, यस्मिन् देशे अक्षांशाः अष्टसप्तति अंशः अष्टादशकलातुल्याः भवन्ति, तत्र वृश्चिकादयः चत्वारः राशयः अर्थात् वृश्चिकः धनुः मकरः कुम्भश्चैव सदैव दृश्याः भवन्ति नैव भवन्ति, तत्र च वृषादिचत्वारः राशयः अर्थात् वृषः मिथुनः कर्कः सिंहश्च सर्वदा दृश्याः उदिताश्च भवन्ति। अनेनैव प्रकारेण यत्र नवत्यंशमितम् अक्षांशः वर्तते, किं भवति, तुल्यः यदा भवति तदा क्रान्तिवृत्तस्य अर्धभागे मेषादिषड्राशयः सर्वदा उदिताश्च भवन्ति, तत्र च तुलादिषड्राशयः कदापि दृश्याः नैव भवन्ति। स्थिति इयम् उत्तरगोलार्धे भवति, दक्षिणगोलार्धे तु विपरीतप्रकारेण गेयं, तत्र दक्षिणाक्षांशप्रदेशेषु उत्तरीध्रुवं दक्षिणध्रुवञ्च परस्परेण विरुद्धदिशि वर्तेते, तत्र निवसन्तः मानवाः स्वकीयम् ऊर्ध्वाधारूपेण मन्यन्ते, तत्र ते नाडीवृत्तं स्वकीयं क्षितिजवृत्तं मन्यन्ते। यदा उत्तरीध्रुवे सूर्यस्य दर्शनं भवति तदा दक्षिणध्रुवे सूर्यस्य अदर्शनत्वात् रात्रिः भवति। अनेनैव प्रकारेण ध्रुव अक्षांशप्रदेशेषु च दिनरात्रिमानस्य परिकल्पना आचार्यैः कृतं वर्तते। उपपत्तिः प्रसङ्गे इदानीं विचार्यते, सूक्ष्मदृष्ट्या विविच्यते मया, अक्षांशवशेन राशीणां दृश्यादृश्यत्वम् अनेन क्षेत्रेण द्रष्टुं शक्यते, पश्यन्तु तावत् क्षेत्रमिदम्। अत्र क्षेत्रेऽस्मिन् ऊपु दध याम्युत्तरवृत्तं वर्तते, उध्रु इत्युक्ते उत्तरध्रुवः वर्तते, दध्रु इत्युक्ते दक्षिणध्रुवः वर्तते, कूप इत्युक्ते नाडीवृत्तं वर्तते, कख इत्युक्ते ऊनसप्तति अंशः विंशति कला अक्षांशप्रदेशः वर्तते, तदनन्तरं गघ इत्युक्ते अष्टसप्तति अंशः पञ्चदशकला अक्षांशप्रदेशः वर्तते, प ऊपु इत्युक्ते उत्तरगोलार्धः, पू द प इत्युक्ते दक्षिणगोलार्धः। उदाहरणत्वेन पश्यन्तु, अद्यत्वे अष्टसप्तति अंशः पञ्चदशकला अक्षांशप्रदेशः आर्कटिकसमुद्रप्रदेशः देशः विद्यते, तत्र वृश्चिकादिचत्वारः राशयः दृश्याः कदापि न भवन्ति, तत्र वृषादिचत्वारः राशयः एव सर्वदा दृश्याः भवन्ति, एवं च ऊनसप्तति अंशः विंशतिकला अक्षांशप्रदेशः फिनलैण्ड् प्रदेशस्य उत्तरिभागे विद्यते, तत्र धनुमकरराशिः कदापि उदिताः नैव भवति, तत्र मिथुनकर्कराशौ एव सर्वदा उदितौ भवतः। अनेनैव प्रकारेण उच्चाक्षांशप्रदेशेषु राशीणाम् उदयास्तमानं वा उदयास्तस्य ज्ञानं कर्तुं शक्यते। अत्र किञ्चित् विशेषः विविच्यते, दत्तावधानेन शृण्वन्तु। क्रान्तिवृत्तस्य यः प्रदेशः तिर्यक्स्थितो भवति तद् अल्पेन कालेन, यत् च ऊर्ध्वस्थितो भवति तत् महत्ता कालेन राशेः उदयं प्राप्नोति, अतः प्रत्येकराशेः उदयमानं समानं न भवति, यद् राशिः येन कालेन उदयं याति तत् सप्तमम् अस्तम् उपयति च, अतः क्रान्तिवृत्तस्य अर्धः सततं क्षितिजात् ऊर्ध्वं तिष्ठति, सूर्यः क्रान्तिवृत्ते सर्वदा पर्यटति, क्रान्तिवृत्ते सूर्यः द्वादश अहोरात्रवृत्तेषु क्रमेण भ्रमति, तत्र कर्कादौ परमाक्रान्तिः उत्तरीगोलार्धे, दक्षिणगोलार्धे च मकरराशौ परमाक्रान्तिः भवति। प्राचीनकाले परमक्रान्तिः मानम् आचार्यैः चतुर्विंशति अंशमितं स्वीकृतं, परन्तु अद्यत्वे परमक्रान्तिमानम् अपचीयत्वात् त्रयोविंशति अंशः षड्विंशतिकलामितं स्वीकृतं वर्तते, इदमपि स्थिरमानं न विद्यते, इदमपि क्रमेण अयनचलनत्वात् अपचीयते। तत्र परमक्रान्तिं विहाय विज्ञाय परमक्रान्त्यूननवत्यंश
अल्प अक्षांश प्रदेशेषु सदोदित अनुदित राशि आदीनां ज्ञानं क्रियते। क्रांतिवृत्तस्य यस्य राशेः उदयास्तस्य सप्तम राशेः उदयास्तमनं जायते। अनेन किं भवति, सायन मिथुनादौ कर्कान्ते च चत्वारिंशत् कलोत्तर विंशत्यंशम्, अर्थात विंशति अंश चत्वारिंशत् कला मितोत्तर क्रांति निदर्शनात्, तदून नवत्यंश अर्थात ऊन सप्तति विंशति कला त्रिंग नवरस पलाक्षां पलांश प्रदेशेषु उत्तर गोलार्धे मिथुनादितः कर्कांतम यावत् लंबाधिक्रांतित्वात्, यदि द्वयस्य सदोदितत्वं सप्तमस्तम धनु मकर राशि द्वयस्य च सदानुदितत्वं भवति। अतः तत्प्रदेशे मिथुनादितः कर्कांतम यावत् स्थिते सूर्ये मासद्वयात्मक दीर्मानं, धनवादेर मकरांतम यावच्च स्थिते सूर्ये मासद्वयात्मिका रात्रि भवति। एवमेव सायन प्रसादौ सिद्धांते च पादोन द्वादशांश अर्थात एकादश अंशः पंचचत्वारिंशत् कला मित क्रांति दर्शनाच्च, क्रांत्यून नवत्यंश अर्थात अष्टसप्तति अंशः पंचदश कला, अनेन प्रकारेण वाजी सम्मित पलाक्षांश प्रदेशे ब्रसादितः सिद्धांतम यावत् वृष मिथुन कर्क सिंह राशि चतुष्टयम् सदोदितम् तत्सप्तमम् वृश्चिक धनु मकर कुंभ राशि चतुष्टयांच सदा अनुदितम् भवति। अतएव तत्प्रदेशे वृषादितः सिद्धांत सिंहांतम् यावत् स्थिते सूर्य किं भवति, मास चतुष्टयात्मकम् दिनम्, वृश्चिकादेः कुंभांतम् यावत् स्थिते च सूर्ये मास चतुष्टयात्मिका रात्रिः भवति। तत्र ध्रुवद्वये क्रमेण खमध्यौ भवतः, अतो ध्रुवद्वयात् नवत्यंशैर्विधीयमानं वृत्तं नाडीवृत्तमेव ध्रुवनिवासिनां क्षितिजं भवति। अत एव तत्र लम्बांशाभावादुत्तरध्रुवप्रदेशे उत्तरगोलार्धीय मेषमिथुनकर्कसिंहकन्याराशिषट्कं सदोदितं, दक्षिणगोलार्धीय तुलादि षट्राशियश्च सदानुदितं भवति। दक्षिणध्रुवे च विपरीतं भवति अर्थात् तुलादि षट्राशिः सर्वदोदितं, मेषादि षड्राशियश्च सर्वदा अनुदितं भवति। अत एवं ध्रुवे षड्मासात्मकं दिनं षड्मासात्मिका रात्रिश्च भवतीति। अत्र अनेन प्रकारेण दिनरात्रिमानं ज्ञात्वा अर्थात् अस्माकं प्रदेशे यत्र अक्षांशः न किञ्चित् विशेषः वर्तते तत्तद् स्थानेषु दिनरात्रिस्तु समानमेव भवति, अर्थात् षष्ठी घट्यात्मके अहोरात्रे दिनमानस्य सामान्यतया प्रवृत्तिः संजायते। अयि भो मित्राणि, चेत् पाठस्यास्य सारांशरूपेण अध्ययनस्य इच्छा वर्तते तर्हि शृण्वन्तु। ग्रहेषु सूर्यः एव क्रान्तिवृत्ते भ्रमति, क्रान्तिवृत्तम् एव राशिवृत्तम् अपि कथ्यते। कदम्बस्थानात् नवत्यंशैः क्रान्तिवृत्तं निर्मितं भवति, नाडीवृत्ते च ग्रहस्य बिम्बं भवति, ग्रहाणां दैनन्दिनम् उदयास्तं क्षितिजाभिप्रायेण भवतः। क्रांतिवृत्तस्य तिर्यक्स्थितः प्रदेशे राशिः अल्पेन कालेन ऊर्ध्वभागे स्थितो राशिः महता कालेन उदयं याति। सर्वप्रथमं गोले निरक्षदेशस्य क्षितिजवृत्ते सूर्योदयं भवति, ततः चरसंस्कारं कृत्वा अनन्तरं स्वक्षितिजवृत्ते सूर्योदयं भवति उत्तरगोलार्धे। दक्षिणगोलार्धे च विपरीतं गेयं, यतो हि द्वयोः क्षितिजयोः मध्ये अहोरात्रवृत्ते चरखण्डकालः भवति। यस्मिन् देशे ऊनसप्तति अंशतुल्य अक्षांशाः भवन्ति तत्र मिथुन कर्कराशिः सर्वदा उदेति, धनुमकर राशिश्च कदापि क्षितिजोपरि न भवतः। अतः तत्र मासद्वयात्मकं दिनं मासद्वयात्मिका रात्रिश्च तिष्ठति इति। यस्मिन् देशे तत्र अष्टसप्तति अंशः पञ्चदश कलातुल्याः अक्षांशाः भवन्ति तत्र वृषादयः चत्वारः राशयः सदैव उदिताः भवन्ति, वृश्चिकादयश्चत्वारः राशयः कदापि उदिताः नैव भवन्ति। अतः तत्र मासचतुष्टयात्मकं दिनं मासचतुष्टयात्मिका रात्रिश्च भवति। ध्रुवद्वये नवत्यंश अक्षांशप्रदेशे मेषादि षड्राशयः उदिताः, तुलादि षड्राशयः च अनुदिताः भवन्ति। अतः अत्र मासचतुष्टयात्मकं दिनरात्रिप्रमाणं भवति इति सिद्धं भवति। अत्रैव पाठस्य परिपूर्तिः मया क्रियते इत्युक्त्वा प्रणमामि विरमामि। जयतु संस्कृतं, जयतु भारतम्।